विलेपनस्रवेष्टं प्रीत्यर्थे प्रतिक्रियता कुङ्कुमेन पतङ्गचूर्णं समर्पयामि नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि वाहनाय नमः सप्तदिव्याय नमः कृष्णवर्मणे नमः वैष्णवनाराय नमः ज्वालानाराय नमः उदवाहनाय नमः सप्तदिव्याय नमः कृष्णवर्मणे नमः नमस्ते भवात्मनः ततो विष्टश्लाशनाशने अपि स्वाहा तस्मात् वीरजायता विराजो आदिपुरुषात् सजातो अन्तरिक्षस्य प्रज्ञात् भूमिमदोपरः स्वाहा यत्पुरुषेण अवेश आदेवा यज्ञामदन्वत वदन्तो अस्तसीदाज्यं ग्रीष्मो प्रतिष्ठदिवासोद्धार सदिवा येषामस्मिन् लोके बिम्बमानो आद्येन जुहोति तेजो वाच्येन आदित्यते नमः स्वाहा हनुमते नमः स्वाहा सरस्वते नमः स्वाहा नमस्तेऽस्तु भगवान् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवाशिवाय श्रीमन्महादेवाय नमः ॐ प्राणाय स्वाहा ओम अपानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा प्रभं ब्रह्मणे नमो नमः सर्वं कृतं श्री यज्ञेश्वर देवता सुप्रसन्ना चरणारविन्दाः अर्पणमस्तु नमो नमः काण्डद्वयोपाध्याय कर्म ब्रह्म स्वरूपिणे स्वर्गपवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युत गोविन्द माधवानन्द केशव कृष्ण विष्णु ऋषिकेश वासुदेव नमोस्तुते చెప్పండి అందరూ కూడా ఓం స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం बुद्धिं आरोग्यं व्यवसायेन व्यापारेण उद्योगेन पशुगण अभिवृद्धि देहि मे తేజసామసమనద్వే ఆ యజ్ఞేశ్వరుని అడగాలన్నట స్వస్తి అంటే మనందరికీ మంచి జరగాల శ్రద్ధ అంటే మనం చేసేటువంటి పనులు